सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः अथ त्रयोविंशोऽध्यायः। मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वी पतिमिङ्गितकोविधा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुं विश्रम्भेनात्मशौचेन गौरवेन दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं दम्भं च द्वेषं लोभमकं मदम् अप्रमत्तोऽध्यता नित्यं तेजीयां सम्मातोषयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रतां दैवाद्गरीयसः पत्युः आशासानां महाशिषः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितः कृपया ब्रवीत्। कर्दम उवाच दुष्टोऽहमद्य तव मानविमानदायाः शुश्रूषया परमया परया च भक्त्या यो देहिनामयमतीव सुहृत्स्वदेहो नावेक्षितः समुचितः क्षपितुं मदर्थे ये मे स्वधर्मनिरतस्य तपः समाधि विद्यात्मयोगविजिता भगवत्प्रसादाः तानेव ते मदनुसेवनयावरुद्धान् दृष्टिं प्रपश्य वितराम्य भयानशोकान्। अन्ये पुनर्भगवतो भ्रुवुद्विजृम्भ विभ्रंशितार्तरचनाः किमुरुक्रमस्य सिद्धासि भुङ्क्ष्व विभवान् निजधर्मदोहान् दिव्यान् नरैर्दुरधिगान् नृपविक्रियाभिः एवं ब्रुवाणमबला किल योगमाया विद्या विचक्षणमवेक्ष्य गताधिरासीत् सम्प्रश्रय प्रणय विह्वलया गिरीशद् व्रीडावलोकविलसद् हसिताननाः। देवहूतिरुवाच रादम्भतद्विजवृषैतधमोगयोग मायाधिपे त्वयि विभो तथा वैमि भर्तग यस्तेभ्यधायि समयः सकृदङ्गसङ्गो भूयाद्गरीयसि गुणप्रसवः सतीनां तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैष मे कर्षितोऽतिरिरंसयात्मा सिद्ध्येत ते कृतमनोभवदर्शिताया दीनस्तधीश भवनं सदृशं विचक्ष्व। मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्दमो योगमास्थितः विमानं कामगं क्षत्तः तर्ह्येवाविरचीकरते सर्वं कामदुगं दिव्यं सर्वरत्नसमन्वितं सर्वर्युपचयोद्धर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिः पताकाभिः विचित्राभिरलङ्कृतं षड्भिर्विचित्रमाल्याभिः मञ्जुषिञ्चत् षडङ्घ्रिभिः दुकूलक्षौमकौशेयैः नानावस्त्रैर्विराजितम् उपरि विन्यस्त निलयेषु पृथक् पृथक् क्षिप्तैः कशिपुभिः कान्तं पर्यङ्कव्यजनासनैः तत्र तत्र विनिक्षिप्त नानाशिल्पोपशोभितं महामरकतस्थल्या जुष्टं विद्रुमवेदिभिः द्वासु विद्रुमदेहल्या बातं वज्रकपाटवत् शिखरेष्विन्द्रनीलेषु
हेमकुम्भैरधिश्रितं चक्षुष्मत्पद्मरागाग्र्यैः वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैः महार्हैर्हेमतोरणैः हंसपारावतौरातैः तत्र तत्र निकूजितं कृत्रिमान्मन्यमानैः स्वानधिरुह्याधिरुह्य च विहारस्थानविश्राम संवेशप्राङ्गणाजिरैः यतोपजोषं रचितैः विस्मापनं इवात्मनः ईदृग्गृहं तत्पश्यन्तीं नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञः प्रावोच्चत्कर्दमस्वयं निमज्यास्मिन् ह्रदे भीरो विमानम् इदमारुग इदं शुक्लकृतं तीर्थम् आशिषां यापकं नृणां सा तद्भर्तुः समादाय वचः कुवलये क्षणा सरजं बिभ्रति वासो वेणीभूतांश्च मूर्धजान् अङ्गं च मलपङ्केन संचन्नं शबलस्तनम् आविवेश सरस्वत्याः सरः शिवजलाशयम् सान्तः सरसि वेश्मस्ताः शतानि दशकन्यकाः सर्वाः किशोरवयसो ददर्शो उत्पलगन्धयः तां दृष्ट्वा सहसोत्थाय प्रोचुः प्राञ्जलय स्त्रियः वयं कर्मकरिस्तुभ्यं शादिनः करवाम किं स्नानेन तां महार्येण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने दधुरस्यै च मानदाः भूषणानि पराग्यानि वरीयांसि द्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृतासवम् अथादर्शे स्वमात्मानं स्रग्विनं विरजाम्भरं विरजं कृतस्वस्न्ययनं कन्याभिर्बहुमान्वितं स्नातं कृतशिरस्नानं सर्वाभरणभूषितं निष्कग्रीवं वलयिनं कूजत्काञ्चननूपुरं श्रोण्योरध्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हारेण च महार्येण रुचकेन च भूषितं सुदता सुभ्रुवाश्लक्ष्ण स्निग्धा पाङ्गेन चक्षुषा पद्मकोशस्पृधा नीलैः अलकैश्च लसन्मुखं यदा सस्मार ऋषभं ऋषीणां दयितं पतिं तत्र शास्ते सहस्त्रीभिः यत्रास्ते स प्रजापतिः भर्तुः पुरस्तादात्मानं श्रीसहस्रवृतं तथा निशाम्य तद्योगगतिं संशयं प्रत्यपद्यत सतां कृतमलस्नानां विभ्राजन्तीमपूर्ववत् आत्मनो बिभ्रतिं रूपं संवीतरुचिरस्तनिं विद्याधरी सहस्रेण सेव्यमानां सुवाससं जातभावो विमानं तद् आरोहयधमित्रहन् तस्मिन्नलुप्तमहिमा प्रिययानुरक्तो विद्याधरीभिरुपचीर्णवपुर्विमाने बभ्राज उत्कचकुमुद्गनवानपीच्यः ताराभिरावृत इवोड्पतिर्नभस्तः तेनाष्टलोकपविहारकुलाचलेन्द्र द्रोणीष्वनङ्गसकमारुतसौभगासु सिद्धैर्नुतोऽध्युदुनिभात शिवस्वनासु रेमे चिरं धनदवल्ललनावरूति वैश्रम्भके सुरसने
नन्दने पुष्पभद्रके मानसे चैत्ररत्ने च सरे मे रामया रतः भ्राजिष्णुना विमानेन कामगेन महीयसा वैमानिकानत्यशेत चरन् लोकान्यतानिलः किं दुरापादनं तेषां पुंसाम् उद्धाम चेतसां यैराश्रितस्तीर्थपदः चरणो व्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्न्यावान् स्वसंस्थया बहुवाश्चर्यमहायोगी स्वाश्रमाय न्यवर्तत विभज्य नवधात्मानं मानवीं सुरतोत्सुकां रामां निरमयन् रेमे वर्षभोगान् मुहूर्तवत् तस्मिन् विमानवुत्कृष्टां शय्यां रतिकरीं श्रिता न चाबुध्यत तं कालं पत्यापि चेन सङ्गता एवं योगानुभावेन दम्पत्यो रममानयोः शतं यतीयुः शरदः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्तां भावयन्नात्मनात्मवित् नोदाविदाय रूपं स्वं सर्वसङ्कल्पविद्विभुः अतः सा सुषुवे सद्यो देवहूतिस्त्रियः प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्योषति सती स्मयमाना विक्लवेन हृदयेन विदूयता लिकन्त्यधोमुखी भूमिं पदान्नकमने श्रिया उवाच ललितां वाचं निरोध्याश्रुकलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यम् उपोवाह प्रतिश्रुतम् अतापि मे प्रपन्नाया अभयं दातुमर्हसि ब्रह्मन् दुहितृभिस्तुभ्यं विमृग्याः पतयः समाः कश्चित् स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम् एतावतालं कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतेर्हेतुः असत्सु विहितो धिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः सागं भगवतो नूनं वञ्चिता मायया दृढं यत्त्वां विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने त्रयोविंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।